क्रीडार्थम् सुजसि प्रपञ्चमखिलम् क्रीडानुगास्ते जनाः यत्कर्माचरितम् मया च भवतः प्रीत्यै भवत्येव तत् शम्भो स्वस्य कुतूहलस्य करणम् मच्चेष्टितम् निश्चितम् तस्मान् मामकरक्षणम् पशुपते कर्तव्यमेव त्वया बहुविध परितोषबाष्पूरस्फुटपुलकाङ्कित चारु भोगभूमिम् सेव्यमाना प्रपद्ये अमित मुदमृतम् विमलभवत्पदगोष्ठमावसन्तीम् सदय पशुपते सुपुण्यपाकाम् मम परिपालय भक्ति जडता पशुता कलङ्किता कुटिलचरत्वम् च नास्ति मयि देवा अस्ति यदि राजमौले किं पात्र अरहसी रहसी स्वतंत्रबुद्ध्या परिवसितुं सुलभ प्रसन्नमूर्तिगणित फलदायक प्रभुर्मे जगदधिको धिको हृदराजशेखरोस्